अथ नारायणवर्मा यया गुप्तः सहस्राक्षः स वाहानृपसैनिकान् क्रीडन्निव विनिर्जित्य त्रैलोक्यवबुधे श्रियं भगवंस्तन्ममाख्याहि वर्मनारायणात्मकं यथा ददायिनः शत्रून् येन गुप्तो जयन्मृदे बादरायणिरुवाच वृत्तः पुरोहितस्त्वाष्ट्रो महेन्द्रायानुकृत्यते नरा नारायणाख्यं वर्माः तदिहैकमनाशृणु विश्वरूप उवाच दौताङ्ग्रिपाणिराचम्यास पवित्र उदन्मुखः कृतस्वाङ्गकरन्यासो मन्त्राभ्यां वाग्यतशुचिः नारायणमयं वर्मा सन्नह्येद्भय आगते दैवभूतात्मकर्मभ्यो नारायणमयः पुमान् पादयोर्जानरोरुर्वोरुदरैर्हृद्यतोरसि मुखे शिरस्यानपूर्व्यादोङ्कारादीनि विन्यसेत् ॐ नमो नारायणाय एते विपर्ययमथापि वा करन्यासं ततः कुर्याद्वादशाक्षरविद्यया प्रणवादियकाराङ्गुल्याङ्गुष्टपर्वसो न्यसेद्हृदयमुङ्कारं युकारमनुमूर्धनि शकारं तु प्रवोर्मध्येणकारं शकया दिशेत् वेकारं नेत्रयोरिञ्ज्मान्नकारं सर्वसन्धिशो मकारमस्त्रमुद्दिश्य मन्त्रमूर्तिर्भवेद्बुधः सविसर्गं षडन्तं तु सर्वदिक्षु निर्दिशेत् ॐ विष्णवे नमः इति आत्मानं परमं ध्यायेद्ध्येयं शक्शक्तिपर्युतं विद्यातेजस्तपो मूर्तिरिमं मन्त्रमुदाहरेत् ॐ हरिर्विदध्यान्ममदर्वरक्षाम्यस्तङ्ग्रिपद्महापतकेन्द्रपृष्ठे दरारिचर्मा जगदेषु चापापाशान्तधानोष्टगुणोष्टबाहुः जलेषु मां रक्षतु मत्स्यमूर्तिः यादो गणेभ्यो वरुणस्य पाशात् स्थले च माया वटुवामनो व्यात्रिविक्रमः केवत विश्वरूपः दुर्गेषु टव्याजिमुखादिषु प्रभुः पायान्द्रसिंहो सुरयूतः पारिः विमुञ्चतो यस्य महाट्टहासं दिशो विनेधिर्न्यपतंश्च गर्भाः रक्षत्वसौ माध्वनियज्ञकल्पः स्वदंष्ट्रयोन्नीतदरोवराहः रामोद्रिकूटेष्वथ विप्रवासे संलक्षणो व्याद्भरताग्रजो मां मामुग्रधन्वा निखिलात् प्रमादात् नारायणः पातु नरश्च हासात् दत्तस्त्वयोगादथ योगनाथः पायाद्गुणेशः कपिलः कर्मबन्धात् सनत्कुमारोऽवतु कामदेवाते शीर्षो मां पतिदेवहेलनात् देवर्षिवर्यः पुरुषान्तरार्चनात् कूर्मो हरिर्मां निरयादशेषात् धन्वन्तरिर्भगवान् पत्वपत्याद्वन्द्वाद्भयाद्वृषभो निर्जितात्मा यज्ञश्च लोकादुत तत्कृतानो बलो गुणात् क्रोधवशादहीन्द्रः द्वैपायनो भगवान् सम्प्रमोहाद्बुद्धस्तु पाकण्ढगुणात् प्रमादात् कल्किः कलेकालमलात् प्रपातो धर्मावनायोरुकृतावतारः मां केशवो गधया प्रातरव्याद्गोविन्द आसङ्गव आत्तवेणुः नारायणः पातु सदात्तशक्तिः मध्यन्दिने विष्णुररीन्द्रपाणिः देवोपराह्णे मधुग्रधन्वा सायं त्रिधा मावतु माधवो मां दोषे ऋषिकेश उतार्धरात्रे निशीत एकोऽवतु पद्मनाभः श्रीवत्सलक्ष्म्या वररात्र ईशः प्रत्यूष ईशोऽसि धरो जनार्दनः दामोदरो व्यादनसन्ध्यं प्रभाते विष्णुः श्रीमान् भगवान् कालमूर्तिः चक्रं युगान्तानिलतिग्मनेमी बृहमत्समन्ताद् भगवत्प्रयुक्तं दन्धग्दिदन्धग्दरिसैन्यमाशो कक्षं यथा वातसकोहुताशः गदेशनिस्पर्शनविस्फुलिङ्गे निष्पिण्डि निष्पिण्डिजितप्रियासि कूष्माण्डवैनायकयक्षरक्षो भूतग्रहांश्चूर्णय चूर्णयारीन् त्वं यातु धानप्रमथप्रेतमात्रपिशाचन विप्रग्रहघोरदृष्टिन् दरेन्द्रविद्रावय कृष्णपूरितो भीमस्वनोरीन् हृदयानि कम्पयन् त्वं तिग्मधारासिवरारिसैन्यम् ईशप्रयुक्तो मम चिन्ति चिन्ति चक्षुंसि चर्मं चतचन्द्रचादया द्विषामघं नो हरपापचक्षुषाम् यन्नो भयं ग्रहेभ्यो भूत्केतुभ्यो द्रव्य एव च सरीसृपीभ्यो दंष्टृभ्यो भूतेभ्यो घेभ्य एव च सर्वाण्येतानि भगवान्नामरूपास्त्रकीर्तनात् प्रयान्तु संक्षयं सद्यो येन श्रेयः प्रतीपकाः गरुडो भगवान् स्तोत्रस्तोमच्छन्दोमयः प्रभुः रक्षत्वशेषकृत्स्रेभ्यो विश्वक्सेनस्वनामभिः सर्वपद्भ्यो हरिर्नामरूपायानायुधानिनः बुद्धिन्द्रियमनः प्राणान् पान्तु पार्षदभूषणाः यथा हि भगवानेवावस्थितः सतसच्चयत सत्येन तेन नः सर्वे यान्तु नाशमुपद्रवाः यथैकात्मानुभावेन विकल्परैतः स्वयं भूषणायुधलिङ्गाख्या धत्ते शक्तिस्वमायया तेनैव सत्यमानेन सर्वज्ञो भगवान् हरिः
पातुः सर्वैः स्वरूपैर्नः सदा सर्वत्र सर्वगः विदिक्षदिक्षुर्गमतस्समन्तादन्तर्बहिर्भगवान्नारसिंहः प्रहापयन् लोकभयं स्वनेन स्वतेजसा ग्रस्तसमस्ततेजः विश्वरूप उवाच मघवन्निदमाख्यातं वर्मनारायणात्मकं विजेष्य सञ्जसा येन दंशितौ सुरयोतपान् एतद्धारयमाणस्तु यं यं पश्यति चक्षुषा पदा वा संस्पृशेत् सद्यः सद्वसात्समिमुच्यते न कुतश्चिद्भयं तस्या विद्यां धारयतो भवेत् राजदस्य ग्रहादिभ्यो व्याध्यादिभ्यश्च कर्हिचित् इमां विद्यां पुरा कश्चित् कौशिको धारयन् द्विजः योगधारणया स्वाङ्गं जहौ समृधन्वनि तस्योपरि विमानेन गन्धर्वपतिरेकदा ययो चित्ररतस्त्रीभिर्वृत्तो यत्र द्विजक्षयः साङ्गनो न्यपतत्सद्यः सविमानो ह्यवाक्षिराः विद्यामिमां धारयतो व्रतस्यास्ति विलङ्घनात् सभारकिल्यवचनादास्तान्यादेय विस्मितः प्रास्य प्राची सरस्वत्यां स्नात्वा धामः सुमन्वगात् य इदं शृणुयात्काले यो धारयति चादृतः तं नमस्यन्ति बहुतानि मुच्यते सर्वतो भयात् एतां विद्यामधिगतो विश्वरूपाचितकृतुः त्रैलोक्ष्यलक्ष्मी